अथ रुद्राध्यायप्रारम्भः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः। बाहुभ्यामुदते नमः। या ते रुद्रशिवा तनोरघोरापापकाशिनी तया नस्तन्वाशं तामया गिरीशं ताभिचाकशीः। यामिषुं गिरिशं तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताङ्कोरुमाहिग्यसेः पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगदयक्ष्मग्गसुमना असत्। अध्यावोचदधिवक्ता प्रथमो देव्योऽभिषक्। अहेग्गश्च सर्वा अञ्जम्भयन् सर्वाश्च यातु धान्यो धराचेः परासुवा। असौ यस्ताम्रो अरुणवुत बभ्रुः सोमङ्गलाः। ये चैनग्रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाग्रहेण ईमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृश्रन्नदृश्रन्नुदहार्यः स दृष्टो मृळयातिनः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीहृषे। अथो ये अस्य सत्त्वा नो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरार्त्योर्ज्याम्। याश्च ते हस्त इषवः पराता भगवो वप। विज्यन्धनः कपर्दिनो विशल्यो बाणवाँ उत। अनेशन्नस्य या इषव आभुरस्य निषङ्गधिः। परेते धन्वनो हेतिरस्मान् वृणक्तु विश्वताः। अथो ययीषुधिस्तवारे अस्मन्निधेहितम्। या ते हेतिर्मेहुष्टमहस्ते बभूव ते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। अवदत्यधनुष्ट्वग्सहस्राक्षशते शुधे। निशीर्यशल्यानां मुखाः शिवो नः सुमना भव। नमस्त आयोधायानातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम्। मानो वधेः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररेरिषः।
मानस्तोकेतनये मानायोषिमानो गोषुमानो अश्वेषुरेरिषः मानो वीरान् रुद्रभामिनो वधीर्हविष्मन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः नमः षष्पिञ्जराय द्विषेमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमः नमो बभ्रुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमः नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमः नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमः नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमः नमः कृत्स्नाय ताय धावते सत्त्वानां पतये नमो नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमः नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमः नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषङ्गिण यशुधिमते तस्कराणां पतये नमः नमः स्रकायिभ्यो जिघाग्रसद्भ्यो मुष्णतां पतये नमो नमोऽसिमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नमः उष्णीषिणे गिरिचराय कुलञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वायिभ्यश्च वो नमः नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो स्यद्भ्यश्च वो नमः नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमः नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमोऽश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रज्ञहतेभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः
नमो गृत्सेभ्यो गृत्सापतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमः नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः नमो निषादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमश्वरेभ्यो मृगयुभ्यश्च वो नमः नमश्वभ्यः श्वपातिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपताय च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेहृष्टामाय चेषोमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च सवृधे च नमोऽग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरोथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निषङ्गिणे च शुधिमते च नमस्तेक्ष्णेशवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कोप्याय च वट्याय च नमः ईध्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च
नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः षष्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किग्गशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तिने च नमः यिरिण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृद्याय च निवेश्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पाग्यसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नम उद्गुरमाणाय चाभिघ्नते च नम आखिदते च प्रखिदते च नम इषुकृद्भ्यो धनुष्कृद्भ्यश्च वो नमः नमो वह्किरिकेभ्यो देवानाग्रहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहिता आसाम् प्रजानामेषाम् पशूनाम् माभेर्मोरोङ्मोचनः किञ्चन ममत् इमा रुद्राय तमसे कपर्दिने क्षयद्वीराय प्रभरामहे मतीः यथा शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्नानातुरम् या ते रुद्रशिवा तनोः शिवा विश्वाहा भेषजी शिवऋतस्य भेषजीतया नो मृळजीवसे परिणाहेते रुद्रस्य वृज्यात् परित्वेषस्य दुर्मतिर्महीगात् अवस्थिरामघवद्भ्यस्तनुष्वमेढ्वस्तोकायतनयाय मृळ मे हृष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यम् वसान आचर पिनाकम् बिभ्रदागहि विकीरिद्रविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगहेतयोऽन्यमस्मन्निवपन्तु ताः
सहस्राणि सहस्रशो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृते असङ्ख्याता सहस्राणि ये रुद्रा अधिभूम्याम् तेषाग्सहस्रयोजने वधन्वानि तन्मसि अस्मिन्माहत्यर्णवेऽन्तरिक्षे भवा अधि तेषाग्सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाश्चितिकण्ठादिवग्रुद्रा उपश्रिताः केशाग्सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाश्चितिकण्ठाः शर्वा अधः क्षमाचराः तेषाग्सहस्रयोजने वधन्वानि तन्मसि ये वृक्षेषु शष्पिञ्जरा नीलग्रीवा विलोहिताः तेषाग्सहस्रयोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दिनाः तेषाग्सहस्रयोजने वधन्वानि तन्मसि ये पथाम् पाथिरक्षिण ऐलभृदा आयुर्युधाः तेषाग्सहस्रयोजने वधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति सृकाहस्तानि शङ्गिणाः तेषाग्सहस्रयोजने वधन्वानि तन्मसि येऽन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषाग्सहस्रयोजने वधन्वानि तन्मसि य एतावन्तश्च भूयाग्सश्च दिशो रुद्रावीतस्थिरे तेषाग्सहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवि येषाम् वर्षमिषावः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृणयन्तु तेनो वन्तु ते यन्विष्मायश्च नो द्वेष्टितमेषाञ्जम्भे दद्मः नमो अस्तु रुद्रेभ्यो येऽन्तरिक्षे येषाम् वात इषवः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु ते यन्विष्मायश्च नो द्वेष्टितमेषाञ्जम्भे दद्मः नमो अस्तु रुद्रेभ्यो ये पृथिव्या येषामन्नमिषावः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु ते यन्विष्मायश्च नो द्वेष्टितमेषाञ्जम्भे दद्मः ॐ नमो भगवते।